ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनन्ये वचमानय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै नमः। ॐ नमः शिवाय। ॐ श्री गुरुभ्यो नमः। मुगिलचर्ल वेणुगोपाल दत्तात्रेय नमः। ॐ राम दत्तात्रेय नमः। ॐ श्री विष्णवे नमः। ॐ श्री कृष्णाय नमः। श्री गरुड़ कवचम। अस्य श्री गरुड़ कवच स्तोत्र मंत्रस्य नारद ऋषिः वैनतेयो देवतानुष्टुप् मम गरुड़ प्रसाद सिच्यते जपे विनियोगः। शिरो मे गरुडः पातु ललाटं विनतासुतः। नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः। नासिकां पातु सर्पारिः वदनं विष्णुवाहनः। सूर्यसूतानुजः कंठं भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। नखान्नखायुधः पातु कक्षौ मुक्तिफलप्रदः। स्तनौ मे विहगः पातु हृदयं पातु सर्पः। नाभिं पातु महातेजा कटिं पातु सुधाहरः। ऊरू पातु महावीरः जानुनी चण्डविक्रमः। जङ्घे दण्डायुधः पातु गुल्मौ विष्णुरथः सदा। सुवर्णः पातु मे पादौ ताड्यपादाङ्गुली तदा। रोमकूपानि मे वीरः त्वचं पातु भयापहः। इत्येवं दिव्यकवचं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति। त्रिसन्ध्यं यः पठेत् नित्यं बन्धनात् मुच्यते नरः। द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात्। एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। वज्रभञ्जरणामेदं कवचं बन्धमोचनम् इति नारद गरुड संवादे गरुडकवचं सम्पूर्णम्। ॐ श्री गरुड दण्डकम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने। श्रुतिसिन्धुसुधोत्पाद मन्दराय गरुत्मते। गरुडमखिलवेदनीडाधिरूढं विषत्पीडनोत्कण्ठिताकुण्ठवैकुण्ठभीतिकृतस्कन्दनीडेष्वनीडागतिप्रीतरुद्रा। सुकीर्तिस्थानाभोगगाढोपगूढं पुरत्कण्टकव्रातवेदव्यधा वेपमानत् द्विजिह्वादिपां कल्पविष्पाद्यमानस्फटावाटिका रत्नरोचिच्छटा। राजिनीराजितं कान्तिकल्लोलिनीराजितं। जय गरुड सुपर्ण दर्वीकराहार देवादिपाहारहारिन्दिवो गत्पति। क्षिप्तदम्बोलिधाराजिना कल्पकल्पान्तवातूलं वातूलकल्पोदयानल्प। धीरायितोद्यच्चमत्कार दैत्यारिजैत्रध्वजारोह निर्धारितोत्कर्ष। संघर्षणात्मं गरुत्मं मरुत्मं च काधीश।
सत्यादिमूर्ते न कश्चित् नमस्ते नमस्ते पुनस्ते नमः नम इदमहजत् सपर्याय पर्याय निर्यात भक्षा नीलास्मालनोद्वेल पादोदिवीची चपेटा हता गाधपाताल भांकार संक्रुद्ध नागेन्द्र पीडा द्रुणी भाव भास्वन्न खश्रेणये चंडतुंडाय नृत्यद्भुजंग भ्रुवे वज्रिणे दंश्रया तुभ्यमध्यात्मा विद्या विधेया विधेया भवद्दास्यमापादयेधा दयेदाश्च मे मनुरनुगत पक्षिवक्त्र स्फोरत्तारकस्सावकश्चित भानुप्रिया शेखरस्सायतां न श्रीवर्गापवर्गप्रसूतिः परव्योमधामन् वलद्वेषी दर्पज्वलद्वालखिल्य प्रतिज्ञावतीर्न स्थिरां तत्त्वबुद्धिं परां भक्तिधेनुं जगन्मूलकन्धे मुकुन्दे महानन्ददोग्ध्रीं दधीधा मुदा कामहीनाम हीनामहीनान्तका कर्त्रीं सद्गणचरणो नरपरिपाटीन वीनगुम्भगणः विष्णुरथदण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम् विचित्रसिद्धिदः सोऽयं वेङ्कटेश विपश्चिता गरुडध्वजतोषाय गीतो गरुडदण्डकः कवितार्किकसिंहाय कल्याणगुणशालिनी श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः श्रीमते निगमान्तमहादेशिकाय नमः इति श्रीगरुडदण्डकं सम्पूर्णम् ओम श्रीगरुडद्वादशनामस्तोत्रम् सुपर्णं वैनतेयं च नागारिं नागभीषणं जितान्तकं विशारिं च जितं विश्वरूपिणं गरुत्मन्तं खगश्रेष्ठं तार्क्यं कश्यपनन्दनं द्वादशैतानि नामानि गरुडस्य महात्मनः यः पठेत् प्रातरुत्थाय स्नाने वा शयनेऽपि वा विषं नाक्रामते तस्य न च हिंसन्ति हिंसकाः संग्रामे व्यवहारे च विजयस्तस्य जायते बन्धनान् मुक्तिमाप्नोति यात्रायां सिद्धिरेव च इति श्रीगरुडद्वादशनामस्तोत्रं सम्पूर्णम् ओम श्रीगरुड अष्टोत्तरशतनामस्तोत्रम् अद्य करिष्ये नमः। श्रीदेवी उवाच देवदेव महादेव सर्वज्ञ गरुडानिधे रोदुमिच्छामि तार्क्यस्य नाम्नामष्टोत्तरं शतम्। ईश्वरोवाच ऋणुदेवी प्रवक्ष्यामि गरुडस्य महात्मनः नाम्नामष्टोत्तरशतं पवित्रं पापनाशनम्। अस्य श्री गरुडनामाष्टोत्तरशतमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् गरुडो देवता प्रणवो बीजं विद्याशक्तिः वेदादिकीलकं पक्षिराज प्रीच्यते जपे विनियोगः। ध्यानम् अमृतकलशहस्तं कान्तिसम्पूर्णदेहं सकलविभुतवन्द्यं वेदशास्त्रैरचिन्त्यं कनकरुचिरपक्षोद्धूयमानाण्डगोलं सकलविषविनाशं चिन्तये पक्षिराजं। स्तोत्रं वैनतेयगणपतिः काश्यपेयो महाबलः सप्तकाञ्चनवर्णाभः सुवर्णो हरिवाहनः छन्दोमयो महातेजाः महोत्साहो महाबलः ब्रह्मण्यो विष्णुभक्तश्च कुन्देन्दुधवलाननः
చక్రపాణిధర శ్రీమన్నాగార్యర్నాగభూషణః విద్వన్మయో విశేషజ్ఞః విద్యానిధిరనామయః భూతిదో భువనత్రాత భయఘాభక్తవత్సలः సప్తచందోమయపట్టిः సురాసురసుపూజితः భుజంగభుక్కచ్చభాసీ दैत्यहंतारुणानुजः निगमात्मा निराधारो नित्रैगुण्यो निरंजनः निर्विकल्प परं ज्योति परात्परतरः परः शुभांग सुपद शूर सूक्ष्मरूपी बृहत्तनुः विशासी विजितात्मा च विजयो जयवर्धनः अजास्यो जगदीशश्च जनार्दन महाध्वजः घनसंताप विच्छेत्ता जरा मरण वर्जितः कल्याणद कलातीतः कलाधर समप्रभः सोमपसुर संघेशः यज्ञांगो यज्ञभूषणः वज्रांगो वरदो वन्द्यो वायुवेगो वरप्रदः महाजगो विदारी च मन्मथ प्रिय बान्धवः यजुर्नामानुस्तवजः मारगो असुरभञ्जनः कालज्ञ कमलेशश्च कलिदोष निवारणः सोमात्मा च त्रिवृन्मूर्ध्वा मूर्धा भूमा गायत्रिलोचनः सामगानरतस्रग्वी स्वच्छन्दगतिरग्रणीः विनतानन्दन श्रीमान् विजितारातिदङ्कुलः पतद्वरिष्ठसर्वेशमा पापः पापमोचकः अमृतांसो अमृतवपु आनन्दगतिरग्रणी सुधा कुंभधर श्रीमान दुर्धरो सुरभंजनः अग्रे दिग्जय गोपश्च जगदाह्लादकारकः गरुडो भगवान् स्तोत्रः स्तोभस्वर्णवपुस्वरात् विद्युन्निभो विशालांगो विनता दास्यमोचकः इतीदं परमं गुह्यं गरुडस्य महात्मनः नाम्नामश्लोत्तरं पुण्यं पवित्रं पापनाशनं गीयमानं मया गीतं विष्णुनाथमुदीरितं सर्वज्ञत्वं मनोज्ञत्वं कामरूपत्वमेव वा अमरत्वं ऋषित्वं वा गन्धर्वत्वमदात्वमात्वमदापि वा अनिमादिगुणं चैव अष्टभोगं तथा भवेत् इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिः योगिभिः मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च इति ब्रह्माण्डपुराणान्तर्गतं गरुडाष्टोत्तरशतनामस्तोत्रं सम्पूर्णं। लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु। ओम शांति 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 स्वस्ति।